नमस्ते प्रिय प्रेक्षकाः। अत्र श्री वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः एकोनविंशतितमः श्लोकः अहमत्र पठामि। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अतः श्लोकस्य पदच्छेदः अपाने जुह्वति प्राणं प्राणे अपानं तथा अपरे प्राणापानगति रुद्ध्वा प्राणायामपरायणाः। अनन्तरं श्लोकस्य अन्वयः अपरे प्राणायामपरायणाः प्राणापानगति रुद्ध्वा अपाने प्राणं जुह्वति तथा प्राणे अपानं च जुह्वति। अन्ते श्लोकस्य सारांशश्च प्राणायामं कुर्वन्तः केचन योगिवैद्याः प्राणापानयोः योगं विनियन्त्र्य अपानात् प्राणं प्राणात् अपानं च होमं कुर्वन्ति। धन्यवादः।